वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थ विद्यारण्यमुनीश्वरौ नत्वा श्रीभारती तीर्थ विद्यारण्यमुनीश्वरौ विद्यारण्यमुनीश्वरौ अधीमहे पञ्चदशीं कैवल्यपदसिद्धये पञ्चदशीं कैवल्यपदसिद्धये। चित्रदीप प्रकरणं पंचम श्लोकः श्लोक नंबर 5। ब्रह्माद्यास्तम्भपर्यन्ताः प्राणिनोऽत्र जडा अपि ब्रह्माद्यास्तम्भपर्यन्ताः प्राणिनोऽत्र जडा अपि उत्तमाधमभावेन वर्तन्ते पटचित्रवत्। उत्तमादमभावेन वर्तन्ते पटचित्रवत्। चित्रार्पितमनुष्याणां वस्त्राभासाः पृथक् पृथक्। चित्रार्पितमनुष्याणां वस्त्राभासा पृथक् पृथक्। चित्राधारेण वस्त्रेण सदृशा इव कल्पिताः। चित्राधारेण वस्त्रेण सदृशा इव कल्पिताः। पृथक् पृथक् चिदाभासाश्चैतन्याध्यस्तदेहिनाम्।
पृथक् पृथक् चिदाभासा चैतन्यान्यस्तदेहिनाम् कल्प्यन्ते जीवनामानो बहुधा संसरन्त्यमी कल्प्यन्ते जीवनामानो बहुधा संसरन्त्यमी वस्त्राभासस्थितान् वर्णान् यद्वधाधारवस्त्रवत् वस्त्रगान् sorry वस्त्रगान् not वस्त्रवत् वस्त्रगान् वस्त्राभासस्तान् वस्त्रगान् वदन्त्यज्ञास्तथा जीवसंसारं चिद्गतं विदुः वदन्त्यन्यास्तथा जीव संसारं चिद्गतं विदुः चित्रस्तपर्वतादीनां वस्त्राभासो न लिख्यते चित्रस्तपर्वतादीनां वस्त्राभासो न लिख्यते दृष्टिस्तमृत्तिकादीनां चित्राभासस्तथा नहि सृष्टिस्तमृत्तिकादीनां चिदाभासस्तथा नहि चित्रे चतस्रः अवस्थाः दृश्यन्ते चित्रकारेण पटे यत् पटे चित्रं चित्रकारेण लिख्यते तत्र तस्मिन् चित्रे चतस्रः अवस्थाः सन्ति धौतः घट्टितः लाञ्छितः रञ्जितः इति तद्वत् परमात्मनि अपि चतस्रः अवस्थाः सन्ति चित् अंतर्यामी सूत्रात्मा विराट तस्मिन् पटे चित्रकारः पटस्य उपरि मनुष्यादीनां चित्राणि लिखति मनुष्यादीनां पर्वत नद्यादीनां जडानां वस्तूनां चित्राणि अपि लिखति तेन पटस्य विकारः भवति वा न मनुष्यादीनां चेतन मनुष्यादयः सन्ति पटे जडवस्तूनां चित्राणि अपि जडवस्तूनां पर्वत नद्यादीनामपि दृश्यते पटे तेन पटस्य किं भवति पटः तु समानः एव पटस्य उपरि चित्रकारः मनुष्याणां चित्राणि लिखति जडवस्तूनां चित्राणि लिखति तथापि पटः एव पटः समानः एव पटस्य विकारः न भवति तथा एव अस्य जगतः आधारभूतः भवति परमात्मा तस्मिन् परमात्मनि यथा चित्रकारेण पटस्य उपरि लिखितः तथा मायया परमात्मनि जीवाः लिखिताः
प्राणिनः लिखिताः पर्वत नद्याः पर्वतवृक्षादयः पर्वत नदी वृक्षादयः अपि मायया लिखिताः लिखिताः इत्युक्ते सृष्टाः। अतः विद्यारण्यमुनिः वदति यत् यथा मनुष्याणाम् आकाराः चित्रे कल्पिताः भवति तथा एव अस्मिन् चैतन्ये प्रत्यगात्मनि चैतन्ये जीवाः कल्पिताः। जड़ वस्तूनि कल्पिताः ब्रह्मणि प्रत्यगात्मनि जीवाः कल्पिताः ब्रह्मणि ब्रह्मणि प्रत्यगात्मनि ब्रह्मणि जीवाः कल्पिताः तस्मिन् ब्रह्मणि एव जडाः अपि कल्पिताः। तत्र चित्रे मनुष्याः दृश्यन्ते ते वस्त्रं धृतवन्तः इव दृश्यन्ते तदेव वस्त्राभासाः इति उक्ताः। वस्त्राभासाः इत्युक्ते वर्णविशेषैः कल्पिताः ते वस्त्राभासाः। तथा एव सर्वे जीवाः कूटस्थचैतन्ये कल्पिताः सन्ति। किन्तु जीवाः स्वस्वरूपम् अजानन्तः अहम् आत्मा ब्रह्म इति अजानन्तः अहं परिच्छिन्न जीवः संसारी जीवः दुःखी जीवः शरीरमनसङ्घात जीवः इति जीव इति नाम स्वयमेव नामकरणं कृत्वा स्वेन कृत पुण्यपाप कर्मानुसारं विविध योनिषु अनादि अविद्या वासनया विविध योनिषु संसरन्त्यमि। यदा चित्रकारः श्वेते पटे किमपि चित्रं रचयति चित्रे सन्यासिनः वस्त्राणि सन्यासिनः दृश्यन्ते सन्यासिनः वस्त्राणि अपि रक्तवर्णैः दर्शयति चित्रकारः। किन्तु यः मनुष्यः अज्ञानी सः किं चिन्तितवान् सः चित्रगतान् रङ्गान् दृष्ट्वा वर्णान् दृष्ट्वा अथवा तानि कल्पितवस्त्राणि दृष्ट्वा चिन्तयति आधारभूतं श्वेतवस्त्रं रक्तवर्णं जातम् इति चिन्तयति। तस्मिन् चित्रे एव मनुष्यान् रचयति चित्रकारः। बहवः मनुष्याः सन्ति सन्यासिनः सन्ति राजानः सन्ति प्रजाः सन्ति जनाः तत्र इतस्ततः भ्रमन्ति दृश्यन्ते चित्रे सर्वे विविधानि वस्त्राणि धरन्ति। तान् दृष्ट्वा चिन्तयति श्वेतवस्त्रं यत् श्वेतवस्त्रम् आधारभूतं तद्वर्णं जातम् इति। यथा सन्यासिनः वस्त्रं दृष्ट्वा आधारभूत श्वेतवस्त्रं रक्तवर्णं जातं राजानं वस्त्रं दृष्ट्वा पीतवस्त्रं जातं श्वेतवस्त्रम् इति अज्ञानी चिन्तयति।
तदेव तदेव वर्णान् दृष्ट्वा तद्वर्णः आधारवस्त्रस्य तदेव धर्मम् इति मन्यते अज्ञानी। यद्यपि आधारवस्त्रं सर्वथा शुद्धं भवति, निरञ्जनं भवति, निर्लेपं भवति, तथापि अज्ञानेन चिन्तयति आधार श्वेत आधारभूतं श्वेतवस्त्रं किञ्चित् वर्णं जातम् इति चिन्तयति। श्वेतवस्त्रस्य वर्णपरिवर्तनम् अभवत् इति चिन्तयति अज्ञानी। तथा एव अज्ञानिनः जनाः अपि भ्रान्तिवशात् जीवस्य संसारम् आरोपयन्ति। अहं सुखी, अहं दुःखी, मम मरणं जन्म अस्ति, मम मरणम् अस्ति, षड्भावाः सन्ति इत्यादि शुद्ध चैतन्ये आत्मनि आरोपयित्वा मन्यते अहमात्मा संसारी, अहं जीवात्मा संसारी। परन्तु तत् सत्यं न। संसारः केवलं जीवभासमेव। संसारं केवलं कल्पना एव। आत्मनि संसारः न विद्यते। आत्मा तु सदा मुक्तः, संसारी एव आत्मा। किन्तु अज्ञानवशात् अहमात्मा संसारी इति अज्ञानी मन्यते। यदा कश्चित् चित्रकारः पटे चित्रं रचयति, तत्र किं करोति? तत्र द्विविधं वस्तु दर्शयति, सचेतनं जडम् इति। सचेतनं वस्तु, जडवस्तु। सचेतनम् इत्युक्ते तत्र मनुष्याः दृश्यन्ते, पर्वताः, नद्यः अपि दृश्यन्ते, भूमिः दृश्यन्ते, भूमिः दृश्यते, क्षेत्रं दृश्यते। मनुष्याणां शरीरे वस्त्रं दृश्यते, तत्तु भिन्नैः वर्णैः दृश्यते। इत्युक्ते चित्रकारः चित्रयति, भिन्नैः रङ्गैः मनुष्याणां शरीरे वस्त्रं चित्रयति। किन्तु पर्वताः सन्ति, नद्यः सन्ति, तेषां कृते वस्त्राणि न लिखति चित्रकारः। पर्वताः वस्त्रं न धरन्ति, नद्यः वस्त्रं न धरन्ति, भूमिः वस्त्रं न धरति। वस्त्रं तु यत् वस्त्रम् आधाररूपेण अस्ति तदेव अस्ति। वस्त्रं तु सर्वत्र आधाररूपेण अस्ति एव। चित्रे चेतनवस्तु भवतु, जडवस्तु भवतु, वस्त्रं तु पटः तु आधाररूपेण अस्ति एव, शुद्धपटः। परन्तु तस्मिन् एव वस्त्राभासः केवलं मनुष्यादिषु एव दृश्यते, न तु पर्वतादिषु न दृश्यते। इत्युक्ते पर्वताः जडपदार्थाः, पर्वतादयः अचेतनाः, जीवाः सचेतनाः इति अस्मिन् जगति ईश्वरस्य सृष्टौ सचेतनाः अचेतनाः इति भागद्वयम् अस्ति। शुद्धचैतन्यं तु यथा पट वस्त्रम् आधाररूपेण वर्तते दृष्टान्ते, तद्वत् दृष्टान्ते शुद्धचैतन्यं ब्रह्म एव आधाररूपेण अस्ति।
पर्वतः अस्ति, घटः अस्ति, नदी अस्ति, तत्र पाषाणः अस्ति, मठः अस्ति, अस्ति अस्ति इति अत्र अस्तित्वं कुतः आगतः, कस्य अस्तित्वं भवति? अस्ति इति सत्ता तु ब्रह्मणः एव। अस्ति इति सत्ता लोके जगति अस्माभिः दृश्यन्ते बहूनि वस्तूनि अस्ति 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 इति। पटः अस्ति, मठः अस्ति, घटः अस्ति, सर्वः अस्ति एव, अस्ति अस्ति अस्ति। अस्ति इति तत् सत्त्वं वर्तते, तत् न तु वस्तुनः भवति किन्तु ब्रह्मणः एव। किन्तु चिदाभासः इत्युक्ते यत् ब्रह्मचैतन्यं प्रतिबिम्बितं ब्रह्मचैतन्यं यत् अंतःकरणे भासते तदेव चिदाभासः इति उच्यते। सः चिदाभासः प्राणिषु एव भवति, न तु जडवस्तुषु न भवति। चिदाभासः प्रतिबिम्बितचैतन्यम्। अंतःकरणे यत् चैतन्यं प्रतिबिम्बितं भवति, अंतःकरण स्थगित तच्चैतन्यं प्रतिबिम्बितचैतन्यं चिदाभासः इति उच्यते। तत्तु प्राणिषु एव भवति, न तु जडवस्तुषु। जडवस्तुषु न दृश्यते। अतः अस्मिन् जगति सृष्टौ स्थितानां पर्वतादीनां जडवस्तूनां कृते चिदाभासः इत्युक्ते सचेतनत्वं न भवति। यथा चित्रे पर्वतादीनां वस्त्राभासः न भवति तथा अचेतनत्वात् सचेतनत्वं नास्ति। इत्युक्ते अचेतना, ते सर्वे अचेतनाः एव पर्वतादयः जगति। यथा चित्रे दृष्टान्ते वस्त्राभासः न भवति पर्वतादीनां, तथा एव साष्टान्ते पर्वतादीनां मृत्तिकाशिलादीनां जडवस्तूनां चिदाभासः न भवति। यद्यपि सूक्ष्म शरीरम् अस्ति तथापि अंतःकरणे प्रतिबिंबित चैतन्यं प्रतिबिंबितं न भवति। अतः चिदाभासः नास्ति। प्राणिषु एव चिदाभासः। प्राणिषु एव चिदाभासः अंतःकरणे प्रतिबिंबित चैतन्यं भवति। अत्र तदेव अस्मिन् श्लोके आचार्यः वदति। चित्रस्थ नवम श्लोकपर्यन्तम् अस्माभिः दृष्टः। चित्रस्थ पर्वतादीनां वस्त्राभासः न लिख्यते, पर्वतं न लिख्यते, ते वस्त्राणि न धरन्ति। अतः तद्वत् एव सृष्टौ मृत्तिकादीनां चिदाभासः नास्ति। इत्युक्ते अचेतन वस्तूनां चिदाभासः नास्ति इति। इत्युक्ते तेषां अचेतनवस्तूनां चिदाभासः इति उक्ते चेतनत्व प्रकटीकरणे चिदाभासः यः चिदाभासः आवश्यकः तद् नास्ति।
अतः पूर्णतया चेतनत्व प्रकटीकरणं न संभवति जडवस्तूनाम्। अतः एव उक्तम् अत्र चिदाभासः न हि। सूक्ष्म शरीरं दृश्यते। सूक्ष्म शरीरं भवति चेत् स्थूल शरीरं भवति चेत् सूक्ष्म शरीरं भवति एव, किन्तु तत् सूक्ष्म शरीरे तस्मिन् चिदाभासः न दृश्यते, नास्ति। तदेव वयं वयामः इन्हिबिटेड कॉन्शियसनेस। डिग्री ऑफ द मैनिफेस्टेशन ऑफ कॉन्शियसनेस, it is free in living beings, it is among living beings too, it is inhibited in different degrees, completely inhibited in jada vastu दवचिदाभासः न नहि न हि न सन् न नास्ति इति एतत् पर्यन्तं दृष्टवन्तः। इदानीम् अतः जडपदार्थेषु केवलं सत् सत् अंशः एव गृह्यते। सत् अस्ति अस्ति अस्ति, घटः अस्ति, पटः अस्ति अस्ति अस्ति। चिद् अंशः स्फुटः न भवति, चिदंशः न भवति, चित् अंशः चिदाभासः, चिदाभासः अस्ति चेत् चित् अंशः भवति। अतः चिदाभास अभावत्वात् चित् अंशः चैतन्यं सत् चित् आनन्दः तदेव ब्रह्म स्वरूपं। सत् अंशः गृह्यते जडपदार्थेषु, चित् अंशः न भवति। एतत् पर्यन्तं दृष्टवन्तः। इदानीं दशमः श्लोकः। संसारः परमार्थोऽयं संलग्नस्वात्मवस्तुनि। संसार परमार्थोऽयं संलग्नस्यात्मवस्तुनि इति भ्रान्तिरविद्या स्याद् विद्यैषा निवर्तते। इति भ्रान्तिरविद्या स्यात् विद्यैषा निवर्तते। अविद्या का इति उक्तम् अस्ति अस्मिन् श्लोके। अविद्यायाः निवृत्तिः अपि कथं भवति? पूर्वस्मिन् श्लोके आचार्येण स्पष्टीकृतं यत् चित्रे कल्पिताः मनुष्याः वस्त्रं धारयन्ति, वस्त्राभासः। पर्वताः न तु पर्वताः वस्त्रं न धारयन्ति। तथा एव संसारे जीवेषु एव वस्त्राभासः भवति, न तु जडवस्तुषु। सृष्टिस्थितिमृतिकादीनां चिदाभासः न इति। अत्र प्रश्नः भवति, तर्हि सृष्टिस्थितिमृतिकादीनां चिदाभासः न, तर्हि केवलं चेतनवस्तुषु एव, तर्हि बन्धनं किम् अस्ति? मुक्तिः कथं भवति? तर्हि बन्धनं किं बन्धनं? मुक्तिः कथं भवति? तस्य उत्तरमेव अस्मिन् श्लोके आचार्यः ददाति। अत्र आचार्यः संसारस्य वास्तविकं स्वरूपं तथा तस्य निवृत्तेः इत्युक्ते मोक्षस्य उपायमपि आचार्यः अत्र वदति। यदा वयं मिथ्या जगत् सत्यम् इति यदा वयं चिन्तयामः,
इदं जगत् सत्यं तदा एव वयं बद्धाः भवामः। बद्धाः मनुष्याः तदा बद्धाः भवन्ति। अयं संसारः संसारः परमार्थः अयम्। अयं संसारः परमार्थः। परमार्थः इत्युक्ते सत्यः। परमार्थः इति सत्यः। अयं संसारः सत्यः। स्वात्मनि संलग्नः च अस्ति। स्वात्मवस्तुनि संलग्नः संबन्धः च अस्ति इति इति या भ्रान्तिः वर्तते सा एव अविद्या विद्या स्यात्। एषा भ्रान्तिः अविद्या, एषा भ्रान्तिः विद्यया एव निवर्तते। अयं संसारः परमार्थः स्वात्मवस्तुनि संलग्नः इति या भ्रान्तिः वर्तते सा अविद्या स्यात्। सा अविद्या विद्यया, एषा विद्या विद्यया निवर्तते। अज्ञानवशात् मनुष्यः भ्रमं करोति। अज्ञानवशात् मनुष्यः भ्रान्तः भवति। तत्रापि भ्रान्तद्वयं वर्तते। प्रथमं तु मन्यते दृश्यमानः एषः दुःखमय संसारः परमार्थतः सत्यः इति। अयं संसारः सत्यः। तत्तु प्रथम भ्रमः। द्वितीय भ्रमः अस्ति एषः संसारः मम आत्मना सह नित्यं संलग्नः अस्ति। संलग्नः स्वात्मवस्तुनि आत्मना सह संलग्नः, आत्मना सह सम्बन्धः अस्ति। इत्युक्ते आत्मा एव संसारी दुःखी। आत्मा जायते म्रियते इति चिन्तनं। तत् द्वितीय भ्रमः। अतः एषा बुद्ध्यात्मक भ्रान्तिः एव अविद्या इति उच्यते। अविद्या का इति पृच्छेत् एषा बुद्ध्यात्मक भ्रान्तिः एव अविद्या। यथा वस्त्रे कल्पितं दृष्ट्वा कश्चित् अज्ञानी मन्यते तद्वस्त्रं सत्यमेव। यत् वस्त्रं सत्यं तत् मलिनं जातम् इति तद्वत्। आधारवस्त्रस्य किमपि परिवर्तनं भवति, किन्तु अज्ञानी मन्दमतिः चिन्तयति यत् वस्त्रं सत्यं तत् इदानीं मलिनं जातम् इति चिन्तयति। तद्वत् संसार निवृत्तिः। अत्र आचार्यः संसार निवृत्तिविषयं स्पष्टयति। अविद्या अविद्या का अविद्या? अविद्यायाः स्वभावं ज्ञात्वा एव अविद्यायाः निवृत्तिविषये चर्चां कर्तुं शक्यते। अविद्यायाः अर्थः संसारः परमार्थः स्वात्मवस्तुनि संलग्नः इति भ्रान्तिः। अयं संसारः मिथ्या संसारः। जन्ममरण संसारः जन्ममरणात्मक संसारः सुख दुःखात्मक संसारः वस्तुतः सत्यः मम आत्मनि एव लग्नः संलग्नः इति यादृशी बुद्धिः वर्तते सा एव विद्या। परमार्थतः इत्युक्ते परमार्थतः एषः संसारः सत्यः इति सत्यत्व या बुद्धिः
वर्तते सा बुद्धिः तेन आत्मना सह लग्नः भवति इति द्वितीय ब्रह्मः या बुद्धिः वर्तते सा एव विद्या। यदा कश्चित् चित्रस्थं चित्रे स्थितं रंगं दृष्ट्वा तत् आधारवस्त्रस्य धर्ममिति मन्यते अज्ञानी सा भ्रान्तिः। तद्वत् अयं संसारः स्वात्मवस्तुनि स्वस्य आत्मा स्वात्मा तस्मिन् शुद्ध चैतन्ये इत्यर्थः। स्वात्मवस्तुनि इत्युक्ते शुद्ध चैतन्ये तस्मिन् संलग्नः संलग्नः इत्युक्ते संबंधः इति भ्रान्तिः मोघः मिथ्याज्ञानं तदेव अविद्या सा एव अविद्या इति उच्यते। अतः अयं दृश्यमानः संसारः जन्म मरण सुख दुःखादि रूप प्रपञ्चः परमार्थः पारमार्थिकः परमसत्यः स्वात्मवस्तुनि शुद्ध चैतन्ये संलग्नः आश्रितः इति या भ्रान्तिः वर्तते मिथ्याज्ञानं भ्रमः सा अविद्या मूल अज्ञानं तदेव मूल अज्ञानं। तस्याः निवृत्तिः अज्ञानस्य निवृत्तिः अविद्यायाः निवृत्तिः कथं भवति विद्यया ज्ञानेन एव अज्ञाननाशः विद्यया एव विद्या निवर्तते नश्यति बाधिता भवति। कथं विद्यया एव विद्यया विन्दते अमृतम्। अतः एषा विद्या कया गच्छति इति पृच्छेत् एषा विद्या केवलं विद्यया एव ज्ञानेन एव नश्यति। अतः आचार्येण उक्तं विद्या एषा निवर्तते केवलं विद्या एव आत्मज्ञानम् एव एतस्याः भ्रान्तेः नाशं कर्तुं शक्नोति। कोऽपि किमपि केनापि अन्य साधनेन न सम्भवति। विद्यया एव ज्ञानेन एव मोक्षः सिद्ध्यति। यदा मनुष्यः मुमुक्षुः अथवा साधकः जानाति अहं कूटस्थ चैतन्यम् अस्मि मयि एव अयं संसारः कल्पितः कदापि न लग्नः मयि संसारः कदापि न लग्नः न संलग्नः इति यदा जानाति तदा एव अविद्या निवर्तते। यदा वेदान्तवाक्यैः महावाक्यैः विवेकः जायते अहं ब्रह्म अस्मि इति स्वरूपं ज्ञात्वा स्वरूपज्ञानं महावाक्यैः एव सिद्ध्यति। विवेकज्ञानं यदा जायते श्रवणेन यदा जायते आत्मा अहमात्मा असङ्गः निर्विकारः शुद्धः संसारः तु आभासः एव मायाकार्यः एव इति यदा जानाति तदा एव सा भ्रान्तिः स्वयं एव विलीना भवति नश्यति। ज्ञानप्राप्त्यनन्तरं संसारस्य किं भवति संसारस्य प्रतीतिः भवत्येव किन्तु तस्मिन् सत्यत्वबुद्धिः न वर्तते। यद्यपि ज्ञानप्राप्त्यनन्तरं जीवन मुक्तानां कृते अयं प्रपञ्चस्य प्रतीतिः भवति तथापि तस्मिन् सत्यत्वबुद्धिः तेषां कृते तेषाम् अस्मिन् प्रपञ्चे संसारे सत्यत्वबुद्धिः नास्ति। अतः कदापि बन्धः न भवति। तेषां कृते अविद्या समाप्ता एव पूर्णतया समाप्ता एव अतः मुक्तः भवति।
अतः उक्तम् आत्मसाक्षात्कारेण विद्यया ज्ञानेन एव अविद्या निवर्तते। विद्यया विन्दते मृतम् विद्यते हृदयग्रन्थिः छिद्यन्ते छिन्न संशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। तस्मिन् परावरे आत्मसाक्षात्कार प्राप्ते विद्यया ज्ञानेन अविद्या निवर्तते। तदेव अर्थः अस्य श्लोकस्य। इदानीं टीका। एवम् आत्मनि आरोपितस्य अध्यासः। आत्मनि आरोपितः अयं संसारः, अतः आत्मनि आरोपितस्य संसारस्य ज्ञान निवर्त्यत्व सिद्धये तन्मूलभूताम् अविद्याम् आह संसारः इति। स्पष्टमेव। आत्मनि आरोपित संसारः। संसारस्य निवृत्तिः कथं भवति? आरोपितत्वात् ज्ञानेन एव। अतः ज्ञानेन निर्वृत्यत्वम् अस्ति संसारस्य तत्। अतः तन्मूलताम् अविद्याम् आह। संसारस्य मूलभूताम् अविद्या विद्याम् आह। अविद्या का इति अत्र उक्तम्। भ्रान्तिः अविद्या, तेन एव संसारः। संसारस्य निवृत्तिः विद्यया एव इति भवतु। नेक्स्ट श्लोक। आत्माभासस्य जीवस्य संसारो नात्मवस्तुनः। आत्माभासस्य जीवस्य संसारो नात्मवस्तुनः इति बोधो भवेद् विद्या लभ्यते सौ विचारणात्। इति इति बोधो बोधो भवेद् विद्या लभ्यते लभ्यते संविचारणात्। दशमश्लोके अविद्यायाः लक्षणम् उक्तवान्। अविद्यायाः लक्षणं स अविद्या विद्यया एव नश्यति। विद्या इत्युक्ते ज्ञानं। ज्ञानं वास्तविकं स्वरूपं। ज्ञानं तत् किं कथं प्राप्यते इति इत्युक्ते साधनं। साधनं किम् इति अस्मिन् श्लोके आचार्यः स्पष्टीकरोति। आत्माभासस्य जीवस्य संसारः। संसारः आत्माभासस्य जीवस्य एव अस्ति। नात्मवस्तुनः, न आत्मवस्तुनः। आत्मवस्तुनः न। अयं संसारः, दृश्यमानः संसारः आत्माभासस्य जीवस्य, न आत्मवस्तुनः इति बोधः। बोधः इत्युक्ते ज्ञानं विद्या इति बोधः भवेत् इति। यः बोधः जायते सा एव विद्या। पूर्वश्लोके अविद्या का इति उक्तम्। अस्मिन् श्लोके विद्या का विद्या इति पृच्छेत् संसारः आत्मभासस्य जीवस्य एव, न तु आत्मवस्तुनः इति यः बोधः वर्तते सा एव सा विद्या इति। असो विद्या कथं लभ्यते? विचारणात्। विचारेण, सम्यक् विचारेण, शास्त्रविचारेण, आत्मविचारेण एव। आत्मविचारः एव शास्त्रविचारः, शास्त्रविचारः एव आत्मविचारः। विचारेण लभ्यते। संसारः इत्युक्ते जन्म मरण सुख दुःखात्मकः दुःखादयः एव संसारः। संसारः कस्य? आत्माभासस्य। आत्माभासः इत्युक्ते चिदाभासयुक्तस्य। आत्मनः आभासः चिदाभासयुक्तस्य। केषां चिदाभासः अस्ति? प्राणिनां, चेतन वस्तूनां, मनुष्याणां।
वक्तुं शक्यते आत्मभासस्य चिदाभासयुक्तस्य जीवस्य एव संसारः अयं संसारः जन्ममरणात्मक संसारः सुखदुःखात्मक संसारः वर्तते। आत्मभासस्य जीवस्य एव न आत्मवस्तुनः न भवति आत्मवस्तुनः शुद्धचैतन्य रूपस्य कूटस्थस्य न भवति इति बोधः ज्ञानं निश्चितज्ञानं सम्यक् ज्ञानं यदा भवति सा एव विद्या विद्या इति यदा विद्या ज्ञानं भवति तत् ज्ञानमपि कथं लभ्यते प्राप्यते विचारणात् तत्त्वमसि इत्यादि वाक्यानां विचारेण शास्त्रविचारेण लभ्यते। अतः जीवस्य आत्मभासस्य आत्मभास आत्मनः आभासः आभासः इत्युक्ते प्रतिबिम्बम् आत्मनः आभासः यस्मिन् अस्ति तस्य आत्मभासस्य अथवा आत्मनः आभासः अपि वक्तुं शक्यते। आत्मनः आभासः आत्मभासः षष्ठी तत्पुरुषसमासः आत्मनः प्रतिबिम्बः यस्मिन् वर्तते सः आत्मभासः आत्मभासस्य जीवस्य एव संसारः भवति न तु शुद्ध आत्मतत्त्वस्य चैतन्यस्य न। यत् पारमार्थिकतत्त्वं तत् शुद्ध चैतन्य शुद्ध ब्रह्म तस्य न आत्मभासः न इति बोधः अपरोक्षज्ञानं दृढज्ञानं यदा भवति सा एव दृढज्ञानं भवति सा एव विद्या इति। सा विद्या एव अविद्यायाः नाश हेतुः। सा विद्या कथं लभ्यते वेदान्तवाक्यानां विचारेण आत्मानात्मविवेकेन तदेव विचारः इति। विचारणात् इत्युक्ते आत्मानात्म विवेकविचारेण तत्त्वविचारेण लभ्यते। अज्ञानी जीवाः मन्यन्ते अहम् आत्मा संसारी इति। किन्तु अहम् आत्मा संसारी किन्तु संसारः आत्माभासस्य अस्ति न तु आत्मवस्तुनः। यथा दर्पणे मुखस्य प्रतिबिम्बः इत्युक्ते आभासः दृश्यते। दर्पणे कोऽपि दोषः भवतु यद्यपि दर्पणः मलिनः भवति तस्मिन् दर्पणे एव प्रतिबिम्बः दृश्यते मुखस्य प्रतिबिम्बः दृश्यते। प्रतिबिम्बः अपि मलिनः इव दृश्यते। यः प्रतिबिम्बः दृश्यते दर्पणे मुखस्य तद् मलिनः इव दृश्यते किन्तु मुखं वास्तविके मुखे मलिनः न दृश्यते। प्रतिबिम्बितमुखे एव मलिनः दृश्यते। तत्तु आभासस्य दोषः न तु मुखस्य। तत्तु दर्पणस्य दोषः न तु मुखस्य। तद्वत्येव बुद्धौ जीवः चिदाभासः सुख दुःख इत्यादीन् अनुभवति किन्तु यः आधारभूतः वर्तते आत्मा शुद्ध आत्मा तस्य आत्मनः सुख दुःख बंधन इत्यादीनाम् अनुभवः नास्ति। तत्तु सदा शुद्धः निर्विकारः असंगः कूटस्थः एव। अतः यदा विवेकज्ञानं भवति यदा मनुष्यः विवेकज्ञानं प्राप्नोति मुमुक्षुः प्राप्नोति तदा अहं कूटस्थः अस्मि अहम् अकर्ता अहम् अभोक्ता मयि संसारः कल्पितः एव
मम स्वरूपः तु आत्मा एव ब्रह्म ब्रह्म अहं ब्रह्म अस्मि इति स्वरूपं ज्ञात्वा संसारः तु कल्पितः एव इति यः बोधः भवति सा एव विद्या। एषा विद्या कथं सम्भवति? विचारेण एव लभ्यते। कोऽपि किमपि अन्य साधनेन न सिद्ध्यति। अत्र समस्या भवति अविद्या। अतः अविद्यायाः निवृत्तिः अविद्यायाः निवारणं निवृत्तिः अविद्यायाः अपनयनं कथं सम्भवति? विद्यया एव। किमपि साधनेन अन्य साधनेन न सम्भवति। अतः उक्तं विचारणात्। विचारः इत्युक्ते अहं कः, इदं जगत् कथम् आगच्छति, किं सत्यं किं मिथ्या इति सर्वदा श्रवण मनन निदिध्यासन साधनं करणीयम्। सः एव विचारः। विचारः इत्युक्ते श्रवण मनन निदिध्यासन अभ्यासः। विचारः, विचारेण एव अज्ञाननिवृत्तिः भवति। अतः एतेन स्पष्टी भवति यत् संसारः जीवस्य धर्मः न तु आत्मनः। अतः ज्ञानम् आत्मज्ञानं तेन अज्ञानं नश्यति। अहं संसारी इति यत् अज्ञानं वर्तते तत् शास्त्रोक्त आत्मविचारेण एव सिद्ध्यति, न तु अन्यैः साधनैः इति सिद्धं। तदर्थमेव उक्तं विचारणात्। विचारः इत्युक्ते तत्र शास्त्रविना कथं विचारः सम्भवति? शास्त्रविचारः अपि गुरुं विना कथं सम्भवति? गुरुः इत्युक्ते तत्र श्रवणमस्ति। गुरुमुखात् श्रवणं कृत्वा अनन्तरं मननं, तदनन्तरं निदिध्यासनं कृत्वा मनसि यदा दृढज्ञानं सम्भवति तदा अविद्या निवर्तते। अविद्यायाः निवृत्तिः। अतः एव उक्तं विचारणात् इति। विचारेण आत्मविचारेण विवेकज्ञानेन एव मोक्षः सिद्ध्यति। अविद्या अपनयनमेव मोक्षः। अविद्यानाशः एव मोक्षः। मोक्षः इत्युक्ते न तु नूतन वस्तु प्राप्तिः, प्राप्तस्य प्राप्तिः एव। प्राप्तस्य प्राप्तिः तु विद्यया एव भवति। अप्राप्तस्य प्राप्तिः कर्मणा। अतः कर्मणा न मोक्षः, कर्मणा चित्तशुद्धिः एव मोक्षः। मोक्षार्थं ज्ञानम् अपेक्षते। अतः विचारणात् इति उक्तम् अस्ति। इदानीं टीका। केयं विद्या, केयम् इति का इयं विद्या, तल्लाभोपायश्च कः इति आकांक्षायाम्। इयं विद्या का, व्हाट इज दिस विद्या, तल्लाभः कथं विद्यायाः लाभः भवति, तदर्थं कः उपायः इति आकांक्षायां विद्यास्वरूपं, विद्यायाः स्वरूपं, तल्लाभः, तस्य लाभः, लाभस्य उपायः, तल्लाभोपायं च आचार्यः अत्र दर्शयति। आत्माभासस्य इति। आत्माभासः जीवस्य एव, चिदाभासस्य। आत्माभासः इत्युक्ते चिदाभासः। चिदाभासः तु जीवस्य एव। भवतु अनन्तरं सदा विचारये तस्मात् जगज्जीवपरात् मनः। सदा तदा विचारये विचारये तस्मात् जगज्जीवपरात् मनः। जीवभाव जगद्भावबाधे स्वात्मैव शिष्यते। जीवभाव जगद्भावबाधे स्वात्मैव शिष्यते।
विद्या विचारेण एव सिद्ध्यति तस्य फलश्रुतिं दर्शयन् अत्र आचार्यः निरन्तर विचारस्य आवश्यकतां तथा अन्ते किं भवति तदपि आचार्यः अत्र अस्मिन् श्लोके उक्तवान्। अन्तिम तत्र तेन किं भवति विचारः सदा कर्तव्यः। अन्ते किं भवति विचारं कृत्वा कृत्वा अन्ते ज्ञानमेव लभ्यते। तद् ज्ञानं कस्य ज्ञानं ज्ञानेन कस्य बाधः भवति तत् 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 आचार्यः अस्मिन् श्लोके तत् उक्तवान्। तस्मात् जगत् जीव परमात्मनः स्वरूपं सदा विचारयेत्। विचारः इति पूर्वं श्लोके उक्तवान्। कस्य विचारः? जीव जगत् परमात्मनः विचार विषयः कः इति उक्तवान्। विचारयेत्, सदा विचारयेत्, सततं विचारयेत्। तस्मात् अतः अतः इति तस्मात् इति कुतः उक्तवान्? विचाराणात् एव ज्ञानं लभ्यते। अतः तस्मात् विचारयेत् जीव जगत् परमात्मनः स्वरूपम्। जीव भाव जगत भाव बाधे न तो बोधे बाधे सति किम अवशिष्यते? अन्ते किं भवति? विचारस्य अन्ते बाधे कृते जीव भावस्य बाधनं कृत्वा जीव बाधे जगत बाधे अन्ते किम अवशिष्यते? अन्ते स्वात्मा एव आत्मा एव अवशिष्यते। सदा सदा इत्युक्ते निरन्तरं तत्र समय व्यवधानं नास्ति। निरन्तरं 24/7 प्रतिदिनं कर्तव्यं सदा निरन्तरं। तस्मात् अतः तस्मात् इत्युक्ते तस्मात् पूर्वोक्तः कारणात् इति यतः पूर्वमुक्तं विचारणात् विद्या लभ्यते। यतः विचारणात् लभ्यते ततः तस्मात् तदर्थमेव तस्मात् ततः जीव जगज्जीव परमात्मनः जगतः जीवस्य परमात्मनश्च स्वरूपं विचारयेत्, चिन्तनं कुर्यात्। विचारयेत् शास्त्रानुसारं जीवस्य स्वरूपं विचारयेत्, जगतः स्वरूपं विचारयेत्, परमात्मनः स्वरूपं विचारयेत्। विचारं कृत्वा कः सम्बन्धः एतयोः जीव इति विचारः करणीयः। जीवभाव जगद्भाव बाधे बाधः कथं भवति? बाधः इत्युक्ते मिथ्यात्वनिश्चयः एव बाधः। जीवत्वस्य जगत्वम् अस्ति। जगतः जीवत्वस्य जगत् मिथ्यात्वनिश्चये सति कः अवशिष्यते? आत्मा एव अवशिष्यते। निजस्वरूपमेव अवशिष्यते। कूटस्थ चैतन्यमेव अवशिष्टः भवति। अतः तस्मात् कारणात् सर्वदा विचार्येत्, विवेकपूर्वकं चिन्तनं विचारणं कुर्यात्। जीव जगत् परमात्मः जगतः इत्युक्ते दृश्यप्रपञ्चः जगतः। जीवः भोक्ता, कर्ता भोक्ता जीवः। परमात्मा कूटस्थ चैतन्य परमात्मा ब्रह्म इति। जीवभाव जगद्भाव बाधे जीवत्वम् अस्ति। अहं जीवः इति जीवत्व भावनायाः बाधे इत्युक्ते निराकरणे, नेगेशन। जगत्व बाधे, जगत्व भावनायाः अपि बाधे, मिथ्यात्व निश्चये कृते
स्वस्वात्मा एव स्वस्य आत्मा एव अवशिष्टः भवति। जगच्च जीवच्च परमात्मा परात्मा च जीव जगत् परात्मानः परात्मनः। षष्ठी भक्ति परात्मनः इति एकवचनं। जीव जगत् परात्मः इति षष्ठी एकवचनं। जगच्च जीवः च परात्मा च जीव जगत् परात्मानः। षष्ठी देश एकवचनं। जीव जगत् परात्मनः। जीव जगत् परात्मनः। अत्र विचारयेत् कर्मणि षष्ठी। विचारस्य विषयः विषयः कः? जगज्जीव परात्मनः। कर्मणि षष्ठी क्रियायाः विषयः, अतः कर्मणि षष्ठी। विचारयेत् तेन विचारं कृत्वा अन्ते विचारणान्ते किं भवति? जीवभावः, जीवस्य भावः, जगतः भावः, जगद्भावः, जीवभाव जगत् जीवभावः च जगद्भावः च जीवभाव जगद्भावौ तेषां तयोः बाधः निषेधः नित्यात्वनिश्चयः भवति। यदा जीवत्वस्य जगत्वस्य च निवृत्तिः, जीवत्वं जगत्वं च कल्पितत्वम् अस्ति इति ज्ञात्वा, कल्पितः एव जीवत्वं, जगत्वमपि कल्पितमेव। यथा कल्पितत्वम् अस्ति, कल्पितत्वं जीवस्य जगत्वस्य ज्ञात्वा तत्र किं भवति? तयोः निवृत्तिः भवति। अतः अन्ते कः अवशिष्यते? स्वात्मा आत्मा एव अवशिष्यते। अतः जीव जगत् परमात्मा इति विचारणात् पूर्वं भेदत्रयं वर्तते। जगत् दृश्यते, अहं जीवः, परमात्मा अस्ति। अतः भेदबुद्धिः ब्रह्म जगत् इति भेदबुद्धिः वर्तते। तदेव संसारः। संसारस्य स्वरूपः भेदबुद्धिः। भेदबुद्ध्या एव संसारः। अतः भेदबुद्धिः एव संसारः। अभेदबुद्धिः ज्ञानं, विद्या। तेन संसारस्य नाशः भवति। जीवः दृश्यते अस्माभिः। जीवः दृश्यते। जीवः अहं वयं जीवः वयम् वयं सुखदुःखम् अनुभवामः। जगत् दृश्यते, दृश्यमानं जगत्, इदं जगत्, दृश्यं जगत्। अहं जीवः, देहेन्द्रिय मनो बुद्धिभ्यः विलक्षणः चिदाभासः अहं जीवः अस्मि। परमात्मा अस्ति, अधिष्ठानभूतं चैतन्यं ब्रह्मचैतन्यम् अस्ति। इति त्रिपुटी इति त्रिविध भेदः भेदत्रयमस्ति पूर्वम् अज्ञानकाले, अज्ञानावस्थायां। विचारेण किं भवति? यदा विचारं कुर्मः, कृत्वा यदा विचारः परिपक्वः भवति तदा तेषां बाधः भवति। बाधः इत्युक्ते नाशः। नाशः इत्युक्ते न तु वास्तविकतया नाशः। या बुद्धिः, सत्यत्वबुद्धिः पूर्वम् आसीत् तस्य नाशः, तदेव बाधः इति। तदेव बाधः, सत्यत्वबुद्धिनाशः। यथा रज्जौ सर्पभ्रान्तिः निवर्तते विचारेण, तथा एव आत्मनि कल्पितस्य जगद्भावस्य जीवभावस्य च मिथ्यात्वनिश्चयः भवति। बाधः, तदेव बाधः इति उक्तम्।
अतः अन्ते कः अवशिष्यते? इदं जगत् मिथ्या, इदं जगत् मिथ्या, जीवः अपि कल्पितः एव आत्मनि, तदपि जीवत्वं मिथ्या एव। अतः आधारभूतः आत्मा एव कूटस्थ चैतन्यमेव अवशिष्यते। सः आत्मा अखण्डः आनन्दस्वरूपः अहमेव अद्वय आत्मा इति अन्ते आत्मा एव अवशिष्यते। अतः आत्मज्ञानेन मोक्षः लभ्यते। अतः विचारः करणीयः सर्वदा सदा। विचारेण भ्रान्तिनाशः भवति। आत्मा स्वप्रकाश, आत्मा स्वयं प्रकाशः, स्वयं प्रकाशते। आत्मा सदा प्रकाशते एव, स्वप्रकाशः एव आत्मा। स्वे महिम्नि तिष्ठति, प्रतिष्ठितः भवति। सः एव मोक्षः इति, सः एव मोक्षः। अतः मोक्ष उपायः विचारः इति उक्तः। विचारात् लभ्यते विद्या इति उक्तम्। विद्या कथं लभ्यते? विचारात्। कस्य विचारात् लभ्यते विद्या इति आकांक्षायाम् आह। विचारस्य विषयः कः? तद् उक्तम् अस्मिन् श्लोके। सदा इति ननु परात्मा विचार्यतां मोक्षावस्थायां फलरूपेण अवस्थानात् जीव जगतोः विचारः क्व उपयुज्यते इति आशंक्य तयोः अपवादेन परमात्मा अवशेषणे उपयुज्यते इति आह। परमात्मा विचार्यताम् इति मोक्षार्थं कस्य विचारः करणीयः? परमात्मनः। परमात्मा विचार्यतां मोक्षावस्थायां फलरूपेण अवस्थानात् जीव जगत विचारः। किमर्थं जीव विचारः, जगतः विचारः, जीव जगतः विचारः? तेन किं प्रयोजनम् इत्युक्ते तेषां जगतोः तयोः बाधनेन एव, अपवादेन एव परमात्मा अवशिष्यते, अवशेषणे उपयुज्यते। परमात्मा एव अवशिष्यते इति ज्ञानं सम्भवति। अतः एव जीव विचारः, जगतः विचारः उपयुज्येते एव इति आचार्येण उक्तम्। Why should we discuss the vichara of jiva and jagat? Because Veda buddhi asti, Veda buddhi apanayane जीव जगतोः विचारः अपि कर्तव्यः एव। तेन परमात्मा एव अन्ते अवशिष्यते। परमात्मा, सः परमात्मा, अहमात्मा इति, ब्रह्म इति अवशिष्यते इति उक्तम्। नेक्स्ट श्लोक we will see. Next slide. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः। धन्यवादः जी।